ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट् शिवतराय च सर्वज्ञत्वात्मने हस्ताय फट् भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् आपाताळनभस्तलान्तभुवन ब्रह्माण्डमाभिस्फुरत् ज्योतिष्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेदीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाष्कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमाला।